विश्वं विष्णुर्वसत्कारो भूतभव्याभवत्प्रभुः भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यया पुरुषसाक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधाना पुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानो भूतादिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू सिंहुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्पष्टा स्तविष्टः स्थविरो ध्रुवः अग्राह्या शाश्वतकृष्णो लोहिताक्षो प्रदद्धनः प्रभूता सितकुब्धामा पवित्र